चामपि यो राजा समवायं समीयुषां तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहं सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तम् वीरं प्रणमाम्यहम् यो महापुरुषो व्यापी महाब्दौ कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम् माम्यहम् तेजसाप्यायितायिष्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहं सर्वतोमुखतायना लीलया दर्शितारणे राक्षसेश्वरयोधानाम् तं वन्दे मुखम् नृभावन्तु प्रपन्नानां हिनस्ति च सदा रुजं नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहं यस्माद्विभ्यति बिभ्यति वातार्कज्वलनेन्द्राः सं यं पापानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसन्ततिं पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो मृत्युं निजदासानाम्, मारयत्यति चेष्टः तत्रापि निजदासार्धौ मृत्युमृत्यूनमाम्यहं यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानाम् नमनीयं नमाम्यहं नमाम्यहम् आत्मभावं समुक्षिप्या दास्यं चैवुत्तमं भजेऽहं प्रत्यहं रामं सशीतं सहलक्ष्मणं नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिववत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पटेदनुदिनं यस्तु सरामे भक्तिमान् भवेत् इदं हनुमता प्रोक्तौ मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु तरा मे भक्तिमान् भवेत् तिरश्चामपि यो राजा समवायं समीयुषाम् तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहं सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तं वीरं प्रणमाम्यहम् यो महापुरुषो व्यापी महाब्धौ कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम् माम्यहम् तेजसाप्यायितायिष्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहं सर्वतोमुखतायना लीलया दर्शितारणे राक्षसेश्वरयोधानां तं वन्दे मुखम् नृभावन्तु प्रपन्नानाम् हिनस्ति च सदा रुजं नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहम् यस्माद् बिभ्यति वातार्कज्वलनेन्द्राः सं मृत्यवः भयं तनोतिपानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसंततिम्, पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो निजदासानां मारयत्यति चेष्टदः तत्रापि निजदा सार्धं मृत्यु मृत्यू नमाम्यहम् यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम् आत्मभावं समुत्क्षिप्या दास्यं चैवरघुत्तमं भजेहं प्रत्यहं रामं स्वशीतं सह लक्ष्मणं नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिववत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पटेदनुदिनं यस्तु सरा मे भक्तिमान् भवेत् इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पटेदनुदिनं यस्तु मे भक्तिमान् भवेत् तिरश्चामपि यो राजा समवायं समीयुषां तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहम् सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तं वीरं प्रणमाम्यहम् यो महापुरुषो व्यापी महाब्दौ कृतसेतुकः येन जटायुश्च महाविष्णुं नमाम्यहम् तेजसाप्यायितायिष्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहम् सर्वतो मुखतायेना लीलया दर्शितारणे राक्षसेश्वरयोधानां तं वन्दे मुखं। नृभावन्तु प्रपन्नानां हिनस्तिच नस्ति सदारुजम् नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहं यस्माद् बिभ्यति वातार्कज्वलनेन्द्राः सं भयं भयं तनोतिपानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसन्ततिं पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो मृत्युं निजदासानां मारयत्यति चेष्टः तत्रापि निजदासाधं मृत्युं मृत्यू नमाम्यहम् यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम् आत्मभावं समुत्क्षिप्य दास्यं चैव रघुत्तमं भजेऽहं प्रत्यहं रामम् सशीतं सह लक्ष्मणं नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवम् पटेदनुदिनं यस्तु सरामे भक्तिमान् भवेत् इदं हनुमता प्रोक्तं मन्त्रराजात्मकौ स्तवं पटेदनुदिनं यस्तु सरामे भक्तिमान् भवेत् तिरश्चामपि यो राजा समवायं समीयुषाम् तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहं सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तम् वीरं प्रणमाम्यहम् यो महापुरुषो व्यापी महाब्दौ कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम् माम्यहम् तेजसाप्यायितायिष्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहं सर्वतो लीलया दर्शितारणे राक्षसेश्वरयोधानाम् तं वन्दे मुखम् नृभावन्तु प्रपन्नानां हिनस्ति च सदा रुजं नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहं यस्माद्विभ्यति बिभ्यति वातार्कज्वलनेन्द्राः सं मृत्यवः यं तनोतिपानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसन्ततिं पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो मृत्युं निजदासानाम् मारयत्यति चेष्टदः तत्रापि निजदासाधौ मृत्युमृत्यू न माम्यहं यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयम् नमाम्यहम् आत्मभावं समुत्क्षिप्या दास्यं चैवुत्तमं भजेऽहं प्रत्यहं रामं सशीतं सह लक्ष्मणं नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिवत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पटेदनुदिनं यस्तु सरा मे भक्तिमान् भवेत् इदं हनुमता प्रोक्तम् स्तवम् पटेदनुदिनं यस्तु तरा मे भक्तिमान् भवेत् तिरश्चामपि यो राजा समवायं समीयुषाम् तथा सुग्रीवमुख्यानाम् यस्तं वन्द्यं नमाम्यहं सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तं वीरं प्रणमाम्यहम् यो महापुरुषो व्यापी कृतसे महा कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम् माम्यहं तेजसाप्यायितायिष्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं सर्वतो मुखतायेना लीलया दर्शितारणे राक्षसेश्वर तं वन्दे मुखम् नृभावन्तु प्रपन्नानाम् हिनस्ति च सदा रुजं नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहम् यस्माद्बिभ्यति वातार्कज्वलनेन्द्राः सं मृत्यवः भयं तनोतिपानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसंततिम्, पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो मृत्युं निजदासानां मारयत्यति चेष्टदः तत्रापि निजदा सार्धं मृत्युमृत्यू नमाम्यहम् यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम् आत्मभावं समुक्षिप्य दास्यं चैवरघुत्तमं भजेऽहं प्रत्यहं रामं ससीतं सह लक्ष्मणं नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिववत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पटेदनुदिनं यस्तु सरा मे भक्तिमान् भवेत् इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पटेदनुदिनं यस्तु मे भक्तिमान् भवेत् इति हनुमत्कल्पे श्रीहनुमन्त्रराजात्मकस्तवराजः सम्पूर्णम्